నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం ఆదివారం రోజు శ్రీ సూర్యనారాయణ యొక్క ఆరాధన చేస్తే అనారోగ్య సమస్యలు మరియు ఆర్థిక ఇబ్బందులు తొలగిపోతాయి మరియు జీవితంలో ప్రతి పనిలోనూ సమస్యలన్నీ తొలగి ఆయుర ఆరోగ్యాలతో ఇష్టైశ్వర్యాలతో తూగుతారు కనుక ఆదివారం శ్రీ సూర్యనారాయణ యొక్క సూర్యాష్టోత్తర శతనామ స్తోత్రాన్ని సూర్యాష్టోత్తర శతనామ స్తోత్రాన్ని సూర్యుడికి అభిముఖంగా నిచ్చొని ఈ నూట ఎనిమిది సూర్యనామాలను పఠించిన వారికి అతడి అనారోగ్య సమస్య అయినా సరే తీరిపోయి పూర్ణ ఆరోగ్యవంతులవుతారు కనుక ఈ సూర్యాష్టోత్తర శతనామాలను పఠించి సూర్యానుగ్రహానికి పాత్ర సూర్యాష్టోత్తర శతనామాని ॐ सूर्याय नमः ॐ मर्यम्णे नमः ॐ बगाय नमः ॐ त्वष्टे नमः ॐ पुष्णे नमः ॐ मार्काय नमः ॐ सवित्रे नमः ॐ रवये नमः ॐ गभस्तीमते नमः ॐ अजाय नमः ॐ कालाय नमः ॐ नृत्यवे नमः ॐ दात्रे नमः ॐ प्रवाकराय नमः ॐ पृथिव्यै नमः ॐ अपाय नमः ॐ तेजसे नमः ॐ काय नमः ॐ वायवे नमः ॐ परायणाय नमः ॐ सोमाय नमः ॐ बृहस्पतये नमः ॐ शुक्राय नमः ॐ बुधाय नमः ॐ मङ्गारकाय नमः ॐ इन्द्राय नमः ॐ विवस्पते नमः ॐ दीप्तांशवे नमः ॐ सुचये नमः ॐ सौरये नमः ॐ शनेश्वराय नमः ॐ ब्रह्मणे नमः ॐ विष्णवे नमः ॐ रुद्राय नमः ॐ स्कन्दाय नमः ॐ वैष्णवणाय नमः ॐ यमाय नमः ॐ वैद्युत्याय नमः ॐ जटाराय नमः ॐ आग्नये नमः ॐ मैन्दनाय नमः ॐ तेजसाम्पतये नमः ॐ धर्मत्वजाय नमः ॐ वेदकर्तये नमः ॐ वेदङ्गाय नमः ॐ वेदवाहनाय नमः ॐ कृताय नमः ॐ त्रेत्रे नमः ॐ द्वावराय नमः ॐ कलये नमः ॐ सर्वमराष्टयाय नमः ॐ कालाकाष्ठाय नमः ॐ मुहूर्ताय नमः ॐ पक्षाय नमः ॐ मासाय नमः ॐ ऋतवे नमः ॐ संवत्सरकराय नमः ॐ अश्वत्थाय नमः ॐ कालचक्राय नमः ॐ विभावसवे नमः ॐ पुरुषाय नमः ॐ शाश्वताय नमः ॐ योगिने नमः ॐ व्यक्ताव्यक्ताय नमः ॐ सनातनाय नमः ॐ लोकाध्यक्षाय नमः ॐ प्रजादक्षाय नमः ॐ विश्वकर्मणे नमः ॐ तमोनुदाय नमः ॐ वरुणाय नमः ॐ सागराय नमः ॐ वंशवे नमः ॐ जिमूताय नमः ॐ जीवनाय नमः ॐ अरिग्ने नमः ॐ भूतश्रयाय नमः ॐ भूतपतये नमः ॐ सर्वभूतनिषेविताय नमः ॐ मनये नमः ॐ सुवर्णाय नमः ॐ भूतादये नमः ॐ कामदाय नमः ॐ सर्वतोमुखाय नमः ॐ जयाय नमः ॐ विशालाय नमः ॐ वरदाय नमः ॐ शीग्रगायाय नमः ॐ प्राणदाराय नमः ॐ धन्वन्तरये नमः ॐ धूमकेतवे नमः ॐ आदिदेवाय नमः ॐ अदिते सुताय नमः ॐ द्वादशात्माय नमः ॐ अरविन्दाक्षाय नमः ओम पित्रे नमः, ओम मात्रे नमः, ओम पितामहाय नमः ओम स्वर्गद्वाराय नमः ओम प्रजाद्वाराय ओम मोक्षद्वाराय नमः ओम देहकर्ते नमः, ओम नम नमः, ओम विश्वात्मने नमः, ओम विश्वतोमुखाय नमः ओम चराचरात्मने नमः ॐ सूक्ष्मात्मने नमः मैत्रेण वपुषान्विताय नमः ॐ सर्वभूतनिसेविताय नमः ॐ सर्वभूतनिषेविताय नमः ॐ सर्वभूतनिसेविताय नमः ॐ सर्वभूतनिसेविताय नमः ॐ सर्वभूतनिसेविताय नमः ॐ सर्वभूतनिसेविताय नमः ॐ सर्वभूतनिषेविताय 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 नमः